एकादशस्कन्धः अथैकविंशोऽध्यायः 21st chapter। श्रीभगवानुवाच य एतान्मत्पतो हित्वा भक्तिज्ञानक्रियात्मकान् क्षुद्रान् कामांश्चलैः प्राणैः जुषन्तः संसरन्ति ते श्रीभगवानुवाच स्वे स्वेऽधिकारे या निष्ठा सगुणः परिकीर्तितः विपर्ययस्तु दोषः स्यादुभयोरेष निश्चयः शुद्धि अशुद्धि विधीयेते समानेषु अपि वस्तुषु द्रव्यस्य विचिकित्सार्थं गुणदोषौ शुभाशुभौ धर्मार्थं व्यवहारार्थं याथार्थम् इति च नघ दर्शितोऽयं मया चारो धर्ममुद्वहतां धुरम् धर्मार्थं व्यवहारार्थं याथार्थम् इति चान्मया दर्शितोऽयं मया चारो धर्ममुद्वहतां धुरम् भूमि अम्बग्निता अग्निलाकाशा भूम्यम्बु अग्नि अनिलाकाशा भूताना पञ्चधातवः ब्रह्मस्थावरादीनां शारीरा आत्मसंयुताः वेदेन नाम रूपाणि विषमानि समेष्वपि
धातुषूद्धव कल्प्यन्ते तेषां स्वार्थसिद्धये आदशोद्धवकल्पयते तेषां स्वार्थसिद्धये आदशोद्धवकल्प्यन्ते तेषां स्वार्थसिद्धये देवेन नामरूपाणि क्षमाणामशुभैषुनि आदशोद्धवकल्प्यन्ते तेषां स्वार्थसिद्धये देशकालादिभावानां वस्तूनामम सत्तम देशकालादिभावानां वस्तूनां मम सत्तमा देशकालादिभावानां वस्तूनां मम सत्तमा गुणदोषौ विधीयेते नियमार्थं हि कर्मणाम् विधीयेते नियमार्थं हि कर्मणाम् गुणदोषो विधीयेते नियमार्थं हि कर्मणाम् देशकालादिभावानां वस्तूनां मम सत्तमा गुणदोषो विधीयेते नियमार्थं हि कर्मणाम् अकृष्यसारो देशानाम् अब्रह्मण्यः अशुचिर्भवेत् कृष्णसारोऽपि सौवीर कीकटा संस्कृतेरिणम् कर्मण्यो गुणवान् कालः द्रव्यदस्वत एव वा यतो निवर्तते कर्ण स दोषो कर्णकस्मृतः निवर्तते कर्म सदोषो कर्मकस्मृतः यतो निवर्तते कर्म सदोषो कर्मकस्मृतः कर्मण्यो गुणवान् कालात् द्रव्यदस्वत एव वा यतो निवर्तते कर्म सदोषो कर्मकस्मृतः द्रव्यस्य शुद्धि अशुद्धि च द्रव्येन वचनेन च द्रव्यस्य शुद्धि अशुद्धि च द्रव्येण वचनेन च द्रव्यस्य शुद्धि अशुद्धि च द्रव्येण वचनेन च संस्कारेणाथ कालेन महत्त्वाल्पतयाथवा संस्कारेणाथ कालेन महत्त्वाल्पतयाथवा संस्कारेणाथ कालेन महत्त्वाल्पतयाथवा द्रव्यस्य शुद्धि अशुद्धि च द्रव्येण वचनेन च संस्कारेणाथ कालेन महत्त्वाल्पतयाथवा शक्त्या शक्त्याथवा बुद्ध्या समृद्ध्या च यदात्मने शक्त्याथवा बुद्ध्या समृद्ध्या च यदात्मने शक्त्या शक्त्याथवा बुद्ध्या समृद्ध्या च यदात्मने अघं कुर्वन्ति हि यथा देशावस्थानुसारतः कुर्वन्ति यथा देशावस्थानुसारतः अघं कुर्वन्ति यथा देशावस्थानुसारतः शक्त्या शक्त्याथवा बुद्ध्या समृद्ध्या च यदात्मने अघं कुर्वन्ति यथा देशावस्थानुसारतः धान्यदार्वस्ति तन्तूनां रसतैजसमर्चर्मणाम् धान्यदावस्थितन्तूनां रसतैजसचर्मणाम् धान्यदावस्थितन्तूनां रसतैजसचर्मणाम् कालवायु अग्निमृत्तो यैः पार्थिवानां युतायुतैः कालवायु अग्निमृत्तो
अमेद्यलिप्तं यज्ञेन गन्धं लेपं व्यपोहति भजते प्रकृतिं तस्य तच्छौचं तावदिश्यते ज्ञानदानतपोवस्तावीर्यसंस्कारकर्मभिः मत्स्मृत्या च आत्मनः शौचं शुद्धः कर्माचरे द्विजः मंत्रस्य च परिज्ञानं कर्म शुद्धिः मदर्पणम् धर्मः सम्पद्यते षड्भिः अधर्मस्तु विपर्ययः क्वचित् गुणोऽपि दोषस्य दोषोऽपि विधिना गुणः गुणदोषार्थनियमः तद्विदामेव बाधते समानकर्माचरणं पतितानां न पातकम् औत्पत्तिको गुणः संगः न शयानः पतत्यदः यतो यतो निवर्तेत विमुच्येत ततस्ततः एष धर्मो नृणां क्षेमः शोकमोहभयापहः विषयेषु गुणाध्यासात् पुंसः सङ्गस्ततो भवेत् संगा तत्र भवेत् कामः कामादेव कलिर्नृणाम्
संगातत्र भवेत् कामः कामायेव कलिर्नृणा विषयेषु गुणाध्यासंगस्ततो भवेत् संगातत्र भवेत् कामः कामायेव कलिर्नृणा कलेर्दुर्विषः क्रोधः तमस्तम् अनुवर्तते तमसा ग्रस्यते पुंसः चेतना व्यापिनी धृतम् कलेर्दुर्विषः क्रोधः तमस्तमनुवर्तते तमसा ग्रस्यते पुंसः चेतना व्यापिनी धृतम् तया विरहितः साधो जन्तुः शून्याय कल्पते ततोऽस्य स्वार्थविभ्रंशो मूर्छितस्य मृतस्य च तया विरहितः साधो जन्तुः कल्पते ततोऽस्य स्वार्थविभ्रंशो मूर्छितस्य मृतस्य च विषयाभिनिवेशेनात्मानं वेदना परम् वृक्षजीविकया जीवन् व्यर्थं वक्त्र्येव यश्वसन् फलश्रुतिरियं नृणां न श्रेयो रोचनं परम् श्रेयो विवक्षया प्रोक्तं यथा भैषज्य रोचनम् श्रीहरये नमः।